कटाक्षशतकम् मोहान्धकारनिवहं विनिगन्तुमीडे मूकात्मनामपि महाकवितावधान्यान् श्रीकाञ्चिदेशशिशिरीकृतिजागरूकान् एकाम्रनाथ तरुणीकरुणावलोकान् मातर्जयन्ति ममताग्रहमोक्षणानि माहेन्द्रनीलरुचिशिक्षणदक्षिणानि कामाक्षि कल्पितजगत्त्रयरक्षणानि त्वद्वीक्षणानि वरदानविचक्षणानि आनङ्गतन्त्रविधिदर्शितकौशलानाम् आनन्दमन्दपरिकोर्नितमन्तराणां तारल्यमम्ब तव ताडितकर्णसीम्नां कामाक्षि केलति कटाक्षनिरीक्षणानां कल्लोलितेन करुणारसवेळ्ळितेन कल्माषितेन कमनीयमृदुस्मितेन माम् अंचितेन तव किञ्चन कुञ्चितेन कामाक्षितेन शिशिरीकुरुवीक्षितेन साहय्यकं गतवती मुहुरर्जुनस्य मन्दस्मितस्य परितोषितभीमचेताः कामाक्षि पाण्डवचमूरिव तावकीना कर्णान्तिकं चलति हन्तकटाक्षलक्ष्मीः हस्तं क्षणाद्नयतु मे परितापसूर्यम् आनन्दचन्द्रमसमन आनयतां प्रकाशं कालान्धकारसुषमां कलयन् दिगन्ते कामाक्षि कोमलकटाक्षनिशागमस्ते ताटङ्गमौक्तिकरुचा अङ्कुरदन्तकान्तिः कारुण्यहस्तिप शिखामणिना अधिरूढः उन्मूलयतु अशुभपादपम् अस्मदीयं कामाक्षि तावककटाक्षमतङ्गजेन्द्रः छायाभरेण जगतां परितापहारी ताडङ्गरत्नमणितल्लजपल्लवश्री कारुण्यनाम विकिरन् मकरन्दजालं कामाक्षि राजति कटाक्षसं सुरद्रुमस्ते सूर्याशयप्रणयिने मणिकुण्डलांशु लौहित्यकोकनदकाननमाननीया यान्ति तव स्मरहर आननकान्तिसिन्धुं कामाक्षि राजति कटाक्षकलिन्दकन्या प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षि वीक्षणविलासकलापुरन्ध्री सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्नितान्तम् अनयोः इदम् ऐकमत्यम् यान्ति सदैव मरुताम् अनुकूलभावं भ्रूवल्लिशक्रदनुः उल्लसितारसार्द्रा कामाक्षि कौतुकतरङ्गित नीलकण्ठा कादम्बनीव तव भाति कटाक्षमाला गङ्गाम्बसी स्मितमये तपनात्मजेव गंगाधर उरसि नव उत्पलमालिकेव वक्त्रप्रभा सरसि शैवलमण्डलीव कामाक्षि राजति कटाक्षरुचिच्चटाते संस्कारतः किमपि कन्दलितान् रसज्ञ केदारसीम्नि सुधियामुपभोगभाग्यम् कल्याणसूक्तिलहरी कलमाङ्कुरान्नः कामाक्षि कन्दलयतु त्वत् अपाङ्गमेघः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मालिन्यभोगुश्रुतिपथ आक्रमजागरूकः कैवल्यमेव किमु कल्पयते न तानां कामाक्षि चित्रमपि ते करुणाकटाक्षः सञ्जीवने जननि चूतशिलीमुखस्य सम्मोहने शशिकिशोरकशेखरस्य संस्तम्भने च ममताग्रहचेष्टितस्य कामाक्षि वीक्षणकला परमौषधं ते नीलोऽपि रागमधिकं जनयन्मुरपुरारेः लोलोऽपि भक्तिमधिकां दृढयन्नराणां वक्रोऽपि देवि नमतां समतां विधर्म कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः कामद्रुगः हृदययन्त्रणजागरूका कामाक्षि चञ्चलदृगञ्जलमेकलाते आश्चर्यमेव भजतां झटिति स्वकीय सम्पर्क एव विधुनोति समस्तबन्धान्
कुण्ठीकरोतु विपदं मम कुञ्चितभ्रू चापाञ्जितश्रितविदेह भव अनुरागः रक्षोपकारमनिशं जनयन् जगत्यां कामाक्षि राम इव ते करुणाकटाक्षः श्रीकामकोटिशिवलोचन शोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्बसा आर्द्रम् अचिरात् प्रचुरेण शङ्खे केदारमम्ब तव केवलदृष्टिपातं माहात्म्यशेवदिः असौ तव दुर्विलङ्घ्य संसारविन्द्यगिरिकुण्ठनखेलिचुञ्चुः धैर्याम्बुधिं पशुपतेः चुडुकीकरोति कामाक्षि वीक्षण विजृम्भणकुम्भजन्मा पीयूषवर्षशिशिरा स्फुटत् उत्फलश्री मैत्री निसर्गमधुरा कृततारकाप्तिः कामाक्षि संश्रितवति वपुरष्टमूर्तेः ज्योत्स्नायते भगवति तदपाङ्गमाला अम्बस्मरप्रतिभटस्य वपुर्मनोज्ञम् अम्बोजकाननमिव अञ्चित कण्टकाभं भृङ्गीव चुम्बति सदैव सपक्षपाता कामाक्षि कोमलरुचिः तदपाङ्गमाला केशप्रभापटलनीलविधानजाले कामाक्षि कुण्डलमणिच्य छविदीपशोभे शङ्खे कटाक्षरुचिः अङ्गतले कृपाख्या शैलूषिका नटति शङ्करवल्लभे ते अत्यन्तशीतलम् अतन्द्रयतु शनार्दं मस्तोकविभ्रमम् अनङ्गविलासकन्दम् अल्पस्मितं स्मित आदृतम् अपारकृपाप्रवाहं नक्षिप्ररोगमचिरात्मयि कामकोठी मन्दाचरागतरलीकृति पारतन्त्र्या कामाक्षि मन्तरतरां त्वदपाङ्गडोलामारुह्य मन्द मतिकौतुकशालि चक्षुः आनन्दमेति मुहुरर्ध शशाङ्कमौळेः त्रयम्बकं त्रिपुरसुन्दरी कर्म्यभूमिः अङ्गं विहारसरसी करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयं कामाक्षि विश्वमपि वीक्षण भूभृतस्ते वागीश्वरी सकचरी नियमेन लक्ष्मीः भ्रूवल्लरी वशकरी भुवनानि गेहं रूपं त्रिलोकनयनामृतम् अम्ब तेषां कामाक्षि येषु तव भीषणपारतन्त्री माहेश्वरं जडिति मानसमीनमम्ब कामाक्षि धैर्यजलदौ नितरां निमग्नं जालेन शृङ्खलयति त्वदपाङ्गनाम्ना विस्तारितेन विषम आयुधदशको असौ उन्मत्त्यबोधकमलाकरम् अम्बजाड्य स्तम्भेरमं मम मनो विपिने भ्रमन्थौ कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावककटाक्षमहाङ्कुशेन उद्वेलितस्तवकितैः लालितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् धूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरम् अनुग्रहकेसरीन्द्रः स्नेह आर्द्रितां विदलित उत्पलकान्तिचोरां जेतारमेव जगदीश्वरि जेतु कामः मान उद्दतः मकरकेतुः असौ दुनीते कामाक्षि तावककटाक्ष कृपाणवल्ली श्रौतीं व्रजन्नपि सदा सरणिं मुनीनां कामाक्षि सन्ततमपि स्मृतिमार्गगामी कौटिल्यमम्बक कथम् अस्थिरतां च दत्ते चौर्यं च पङ्कजरुचां तदपाङ्गपातः नित्यं श्रुतेः परिचितौ यतमानमम्ब नीलोत्पले निजसमीपनिवासलोलं प्रीत्या एव पाठयति वीक्षणदेशिकेन्द्रः कामाक्षि किन्नु तव काळिमसम्प्रदायं भ्रान्त्वा मुहुः स्तबकितस्मितप्रेणराशौ कामाक्षि वक्त्ररुचिसंचयवारिराशौ आनन्दति त्रिपुरमर्दननेत्रलक्ष्मीः आलम्ब्य
देवि तव मन्दम् अपाङ्गसेतुं श्यामा तव त्रिपुरसुन्दरी लोचनश्रीः कामाक्षि कन्दलितमेधुरतारकान्तिः ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामहो कुवलयैश्च तथा चकोरैः काल अञ्जनं च तव देवि निरीक्षणं च कामाक्षि साम्यसरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगतीषु पूर्वं मन्ये त्रिनेत्रसुलभं तृगिनाद्रिकन्ये धूमाङ्कुरो मकरकेतनपावकस्य कामाक्षि नेत्ररुचिनीलिम चातुरीते अत्यन्तम् अद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिणाकमौळेः आरम्भलेशसमये तव वीक्षणस्य कामाक्षि मूकमपि वीक्षणमात्रनम्रं सर्वज्ञता सकललोकसमक्षमेव कीर्तिस्वयंवरणमाल्यवती वृणीते कालाम्बुवाह इव ते परितापहारे कामाक्षि पुष्करमदः कुरुते कटाक्षः पूर्वपरं क्षणरुचा समुपैति मैत्री मन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मे अपि दुर्गमतरे अपि गुरुप्रसाद साहाय्यकेन विचरन् अपवर्गमार्गे संसारपङ्कनिचये न पतति अमुं ते कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिं कामाक्षि सन्ततमसौ हरिनीलरत्नस्तम्भे कटाक्षरुचिपुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैः मम चित्तस्ति स्तम्भं च बन्धमपि मुञ्चति हन्तचित्रं कामाक्षि काष्ण्यम् अपि सन्ततम् अञ्जनं च बिभ्रन्निसर्गतरलो अपि भवत्कटाक्षः वैवल्यमन्वहम् अनञ्जनतां च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति मन्दस्मितस्थपकितं मणिकुण्डलांशु स्तोमप्रवालरुचिरं शिश्रीकृत आशं कामाक्षि राजति कटाक्षरुचेः कदम्बं उद्यानमम्बकरुणा हरिणक्षणायाः कामाक्षि तावक कटाक्ष महेन्द्रनील सिंहासनं श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविदो मणिकुण्डलश्रीः नीराजन उत्सवतरङ्गितदीपमाला मातक्षणं स्नपय मां तव वीक्षितेन मन्दाचितेन सुजनैः अपरोचितेन कामाक्षि कर्मतिमिरोत्कर भास्करेण श्रेयस्करेण मधुपद्युतितस्करेण प्रेम आपगापयसि मज्जनम् आरचय्य मन्दस्मितांशुकृत भस्मविलेपनेन कामाक्षि कुण्डलमणिद्युतिभिः जटालः श्रीकण्ठमेव भजते तव दृष्टिपातक कैवल्यदाय करुणारस किङ्कराय कामाक्षि कन्दलित विभ्रमशङ्कराय आलोकनाय तव भक्ति शिवङ्कराय मातर्नमोस्तु परतन्त्रितशङ्कराय साम्राज्यमङ्गलविदो मकरध्वजस्य लोल अलक आलिकृत तोरणमाल्यशोभे कामेश्वरी प्रचलत् उत्पल वैजयन्ती चातुर्यमेति तव चञ्चल दृष्टिपातः मार्गेण मञ्जुगजकान्तितमोवृतेन मन्दायमानगमना मदनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरादभिसारिकेव व्रीडानुवृत्तिरमणी कृतसाहचर्या शैवालितां गलरुचा शशिशेखरस्य कामाक्षि कान्तिसरसीं त्वदपाङ्गलक्ष्मीः मन्दं समाश्रयति मज्जनकेलनाय काषायम् अंशुकमिव प्रकटं ददानः माणिक्यकुण्डलरुचिं ममताविरोधी श्रुत्यन्तसीं निरतः सुतरां चकास्ति कामाक्षि तावक कटाक्ष यतीश्वरो असौ पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलदमे मेच्छकिमा ततस्ते कामाक्षि शून्यमुपमानमपाङ्गलक्ष्म्याः शृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमौक्तिकरुचा कृतमन्दहासा श्यामा कटाक्ष सुषमा तव युक्तमेत कामाक्षि चुम्बति दिगम्बरवक्त्रबिम्बं
नीलोत्पलेन मधुपेन च दृष्टिपातक कामाक्षि तुल्य इति ते कथमामनन्ति शैत्येन निन्दति यदन्वकम् इन्दुपादान् पादोरुहेडव यदसौ कलहायते च ओष्ठप्रभावपटलविद्रुममुद्रिते ते ब्रूवल्लि वीचि सुभगे मुखकान्तिसिन्धौ कामाक्षि पूरणलम्बमान कालाम्बुवाहसरणिं लभते कटाक्षः मन्दस्मितैः धवलिता मणिकुण्डलांशुः सम्पर्कलोहितरुचिः तदपाङ्गधारा कामाक्षि मल्लिकुसुमैः नववल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला कामाक्षि शीतलकृपारस निर्जराम्बः सम्पर्कपक्ष्मतरल पश्मलरुचिः त्वदपाङ्गमाला गोभिस्सदा पुररिपोः अभिलष्यमाणा दूर्वा कदम्बकविडम्बनम् आतनोति हृत्पङ्कजं मम विकासयतु प्रमुष्णन् उल्लासम् उत्पलरुचेः तमसां निरोधा दोषानुषङ्गजडतां जगतां दुनानः कामाक्षि वीक्षणविलासदिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्षतमप्ररोरहः प्रत्यङ्मुखं तु नयनं स्तिमितं मुनीनां प्राकाशमेव नयति इति परं विचित्रं कामाक्षि वीक्षणरुचा युधि निर्जितं ते नीलोत्पलं निरवशेषगत अभिमानम् आगत्य तत्परिसरं श्रवणावतं स व्याजेन नूनमभ्यर्थनम् आतनोति आश्चर्यमम्ब मदन अभ्युदय आवलम्बः कामाक्षि चञ्चलनिरीक्षण विभ्रमस्ते धैर्यं विधूय तनुते हृदि रागबन्धं शम्भोः तदेव विपरीततया मुनीनां जन्तोः सकृत्प्रणमतः जगदीड्यतां च तेजस्वितां च निशितां च मतिं सभायां कामाक्षि माक्षिकजरीमिव वैकरीं च लक्ष्मीं च पक्ष्मलयति क्षणवीक्षणं ते कादम्बिनी किमयतेन जलानुषङ्गं भृङ्गावळी किं मुररीकुरुतेन पद्मं किं वा कलिन्दतनया सगतेन गङ्गा कामाक्षि निश्चयपदं न तव अक्षिलक्ष्मीः काकोलपावकतृणीकरणेऽपि दक्षः कामाक्षि बालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽपि अनुपारतं ते चित्तं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूरपरिवर्धितमम्बमोह कन्दोद्गतं भवमयं विषमादमं मे तुङ्गं चिनत्तु तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरि कटाक्षकुटारधारा कामाक्षि घोरभवरोगचिकित्सनार्थम् अभ्यर्थ्य देशिककटाक्ष बिषक्प्रसादा तत्रापि गोपि लभते सुकृती कदाचित् अन्यस्य दुर्लभम् अभागं महौषधं ते कामाक्षि देशिककृपा अंकुरम् आश्रयन्तक नानातोपनियम नाशितपाशबन्धाः वासालयं तव कटाक्षम् अमुं महान्तः लब्ध्वा सुखं समधियः विचरन्ति लोके साकूतसंलपित मुग्धहासं व्रीडानुरागसहचारि विलोकनं ते कामाक्षि कामपरिपन्थिनी मारवीर साम्राज्य विभ्रमदशां सफलीकरोति कामाक्षि विभ्रमबल एकनिधिः विदाय ब्रूवल्लि चापकुटिलीकृतमेव चित्रं स्व अधीनतां तव निनाय शशाङ्कमौळेः अङ्गार्धराज्यसुखलाभम् अपाङ्गवीरः कामाङ्कुर एकनिलयः तव दृष्टिपातः कामाक्षि भक्तमनसां प्रददाति कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनां कालाम्बुवाहनिवगैः कलहायते ते कामाक्षि काളിमदेन सदा कटाक्षः चित्रं ददापि नितराम् अमुमेव दृष्ट्वा स उत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षि मन्मथरिपुं प्रतिपमारताप मोहान्धकार जलदागमनेन नृत्या दुष्कर्म कञ्जुकिकुलं कबलीकरोतु व्यामिश्रमे च करुचिः तदपाङ्गकेकी
कामाक्षि मन्मदरि भोः अवलोकनेषु कान्तं पयोजमिव तावकमक्षिपातं प्रेमागमो दिवसवत् विकचीकरोति लज्जाबरो रजनिवत् मुकुलीकरोति मूको विरिञ्जति परं पुरुषकुरूपग कन्दर्पति त्रिदश राजति किं पचानः कामाक्षि केवलम् उपक्रमकाल एव लीलातरङ्गितकटाक्षरुचः चलं ते नीलालका मधुकरन्ति मनोज्ञनासा मुक्तारुचः प्रकट कन्दले बिसाङ्कुरन्ति कारुण्यमम्बमकरन्दति कामकोटि मन्ये ततः कमलमेव विलोचनं ते आकाङ्क्ष्यमाणफलदानविचक्षणायाः कामाक्षि तावककटाक्षकामधेनोः सम्पर्क एव कथम् अम्ब विमुक्तभाषबन्धाः स्फुटं तनुभृतः पशुतां त्यजन्ति संसार घर्मपरितापजुषामनो नराणां कामाक्षि शीतलतराणि तव ईक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति प्रेमाम्बुराशि सततस्नपितानि चित्रं कामाक्षि तावककटाक्षनिरीक्षणानि सन्दुच्छयन्ति मुहुः इन्धनराशिरीत्या मारदृगः मनसि मन्मथचित्रभानुं कालाञ्जनप्रतिपटं कमनीयकान्त्या कन्दर्पतन्त्रकलया कलितानुभावं काञ्चीविकाररसिके कलुषार्तिचोरो कल्लोलयस्वमयिते करुणाकटाक्षं क्रान्तेन मन्मथमदेन विमोह्यमान स्वान्तेन चूततरुमूलगतस्य पुंसः कान्तेन किञ्चिदवलोकय लोचनस्य प्रान्तेन मां जननि काञ्चीपुरी विभूषे कामाक्षि के अपि सुजनाः त्वदपाङ्गसङ्गे कण्ठेन कन्दलितकाळिमसम्प्रदायाः उत्तम सकल्पितचकोरकुटुम्बपोषाः नक्तं दिवप्रसवभूनयना भवन्ति नीलोत्पलप्रसवकान्तिनिदर्शनेन कारुण्यविभ्रमजुषा तव वीक्षणेन कामाक्षि कर्मजलदेहे कलशीसुतेन पाशत्रयात् भयम् अमी परिमोचनीयाः अत्यन्तचञ्चलम् अकृत्रिमम् अञ्जनं किं जङ्कारभङ्गिरहिता किमु भृङ्गमाला धूमाकुर किमु स्फुताशनसङ्गहीनः कामाक्षि नेत्ररुचिनीलिमकन्दलिते कामाक्षि नित्यम् अयम् अञ्जलिः अस्तु मुक्ति बीजाय विभ्रममद उदयगूर्णिताय कन्दर्पदर्प उद्भवसिद्धिदाय कल्याणदाय तव देवी दिगञ्चलाय दर्पाङ्कुरः मकरकेतनविभ्रमाणां निन्दाङ्कुरः विदलित उत्पलचातुरीणां दीपाङ्कुरः भवतमिस्रकदम्बकानां कामाक्षि पालयतु मां तदपाङ्गपातः कैवल्य दिव्यमणिरोहणपर्वतेभ्यः कारुण्यनिर्जरभयकृतमञ्जनेभ्यः कामाक्षि किङ्करितशङ्करमानसेभ्यः तेभ्यो नमोऽस्तु तव भीषणविभ्रमेभ्यः अल्पीय एव नवम् उत्पलम् अम्बहीनामीनस्य वा सरणिः अम्बुरुहां च किं वा दूरे मृगी दृग् असमञ्जसम् अञ्जनं च कामाक्षि वीक्षणरुचौ तव तर्कयामः मिश्रीभव बसितपङ्किल शङ्कर उरः सीमाङ्कणे किमपि रिङ्गणमाददानः हेलावधूतललितश्रवण उत्पलो असौ कामाक्षि बाल इव राजति ते कटाक्षः प्रौढीकरोति विदुषां नवसूक्तिदाटी चूताटवीषु बुधकोकिललाल्यमानं माद्वीरसंपरिमलं च निरर्गलं ते कामाक्षि वीक्षणविलास वसन्तलक्ष्मीः कूलङ्कषं विदनुते करुणाम्बुवर्षी सारस्वतं सुकृतः सुलभं प्रवाहं तुच्छीकरोति यमुनाम्बुतरङ्गभङ्गीं कामाक्षि किं तव कटाक्षमहाम्बुवाहः जागर्ति देवी करुणाशुकसुन्दरी ते ताटङ्गरत्नरुचिदाडिम
खण्डशोणे कामाक्षी निर्भरकटाक्ष मरीचिपुञ्ज माहेन्द्रनीलमणिपञ्जर मध्यभागे कामाक्षि सत्त्ववलयस्य सगोत्रभावाताक्रामति श्रुतिमसौ तव दृष्टिपातः किं च स्फुटं कुटिलतां प्रकटीकरोति ब्रूवल्लरी परिचितस्य फलं किमेत येषा तव अक्षिषुषमा विषमायुधस्य नारा च वर्षलहरी नगराजकल्ये स्पष्टं करोति शतदा हृदि धैर्यमुद्रां श्रीकामकोटियदसौ श्रीरांशुमौळेः बाणेन पुष्पधनुषः परिकल्प्यमान त्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशाः तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुं मारद्रुगामुकुटसीम्नि लाल्यमाने मन्दाकिनी पयसिते कुटिलं चरिष्णुः कामाक्षि कोपरभसात् बलमानमीन सन्देहमङ्कुरयति क्षणमक्षिपातः कामाक्षि संबलितमौक्तिककुण्डलांशु चञ्चत्स्मितश्रवणचामरचातुरीकः स्तम्भे निरन्तरमपाङ्गमये भवत्या वृद्धश्च कास्तिमकरध्वजमत्तहस्ती यावत्कटाक्षरजनी समय आगमस्ते कामाक्षि तावद् अचिरात् नमतां नराणाम् आविर्भवति अमृत अदीदिति बिम्बमम्ब संवित्मयं हृदयपूर्वगिरीन्द्रशृङ्गे कामाक्षि कल्पविटपीव भवत्कटाक्षः दित्सु समस्तविषयं नमतां नराणां भृङ्गस्य नीलनलिनस्य च कान्तिसम्पत् सर्वस्वमेव हरति इति परं विचित्रम् अत्यन्तशीतलम् अनर्गलकर्मपाक काकोलहारिसुलभं सुमनोभिरेत पीयूषमेव तव वीक्षणमम्ब किं तु कामाक्षि नीलम् इदम् इति अयमेव भेदः अज्ञातभक्तिरसम् अप्रसरद्विवेकम् अत्यन्तगर्वम् अनधीतसमस्तशास्त्रम् अप्राप्तसत्यम् असमीपगतं च मुक्तेः कामाक्षि नैव तव काङ्क्षति दृष्टिपातः पातेन लोचनरुचेः तव कामकोटि पोतेन पातकपयोधिभयातुराणा पूतेन तेन नवकाञ्चनकुण्डलांशुः वीतेन शीतलय भूधरकन्यके माम् एतत्कटाक्षशतकं घनसाररम्यं भक्त्या सकृत्पठति यः कृतनित्यकर्मा तस्मै प्रसीदति तरां किल कामकोटिः धर्मार्थकामम् अतुलं परमं च सौख्यम् इति कटाक्षशतकं सम्पूर्णम्।